49th दशकं भवत्प्रभावा विदुराहि गोपाः तरुप्रपादादिकम् अत्र गोष्ठेः अहेतुम् उत्पात गणं विशङ्क्य प्रयातुम् अन्यत्र मनो वितेनुः तत्रोपनन्दाभिद गोपवर्यो जगौ भवत् प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं बृन्दावनं नाम विराजतीति बृहद्वनं तत्खलु नन्दमुख्याः विधाय गोष्ठीनम् अतक्षणेन त्वदन्वित त्वज्जननी निविष्टः गरिष्ठयानानुगता विचेलुः अनोपमनोज्ञं ध्वनिधेनुपालीः खुरप्रणादान्तरतो वधूभिः भवत् विनोदालपिताक्षराणि प्रपीयनाज्ञायत मार्गदैर्घ्यम् निरीक्ष्य बृन्दावनम् ईशनन्दते प्रसून कुन्द प्रमुखद्रुमौघम् अमोदथाः शाद्वल सान्द्रलक्ष्म्याः हरिन्मणि कुट्ठिमपुष्टशोभम् नवाकनिर्व्यूढ निवासभेदेषु अशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपालीः विमिश्रितः पर्यगलोकथास्त्वम् अराळमार्गागत निर्मलापं मराळकूजाकृत नर्मलापां निरन्तर स्मेर सरोजवक्त्रां कलिन्दकल्यां समलोकयः त्वम् मयूरकेका शतलोभनीयं मयूखमाला शबलं मणीनां विरिञ्च लोकस्पृशम् उच्चशृङ्गैः गिरिं च गोवर्धनम् ऐक्षतास्त्वम् समं ततो गोपकुमारकैः त्वं समन्ततो यत्र वनान्तम् आगाः ततस्ततस्तां कुटिलाम् अपश्यः कलिन्दजां राघवतीम् इवैकाम् तथा विधेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामो अथ कुमारकैस्त्वं समीर गेहाधिप पाहि रोगात् 50th दशकं तरळमधुकृद्वृन्दे बृन्दावने अथ मनोहरे पशुपशिशिभिः साकं वत्सानुपालन लोलुपः हलधरसखो देवशीमन् विचेरिथ धारया गवळमुरळीवेत्रं नेत्राभिराम तनुद्युतिः विहितजगदीरक्षं लक्ष्मीकराम्बुज लालितं ददति चरणद्वन्द्वं बृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं
कमलापते विलसदुलभे कान्तारान्ते समीरण शीतले विपुलयमुनातीरे गोवर्धनाचल मूर्धसूः ललितमुरलीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वम् उदैक्षथाः रभसविलसत्पुच्छं विच्छायतो अस्य विलोकय किमपि वलितस्कन्धं रन्ध्रप्रतीक्षुम् उदीक्षितं तमथ शरणे विभ्रामयन् मुहुः उच्चकैः कुहचन महावृक्षे चिक्षेपित क्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुण्ण क्षोणीरुहक्षत कानने दिवि परिमिलत् बृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमा मूर्ध्वनि ऊर्ध्वं कुतः कुसुमावलीः निपतति तवेत्युक्तो बालैः सहेलम् उदैरयः झटिति दनुज क्षेपणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरसोऽयं नूनं समेति शनैः इति क्वचन दिवसे भूयस्तरे परुषातपे तपन तनया पाथः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुवर्गं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलम् इवापरम् पिबति सलिलं गोपव्राते भवन्तम् अभिद्रुतः सखिल निखिलन् अग्निप्रख्यं पुनर्धृतम् उद्भवन् दलयितुम् अगात् त्रोट्याः कोट्या तदा तु भवान् विभोः खलजनभिदा चञ्चु प्रगृह्य ददारतम् सपदि सहजां संद्रष्टुं वा मृतां खलु पूतनाः अनुजम् अगम् अपि अग्रे गत्वा प्रतीक्षितुम् एव वा शमननिलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो बृन्दं बृन्दावनात् गृहम् अय्यथाः ललितमुरलीनादं दूरान् निशम्य वधूजनैः त्वरितम् उपगम्य राधारूढ मोदम् उदीक्षितः जनित जननी नन्दा समीरेण मन्दिर प्रथितवसते शौरे दूरीकुरुष्व ममामयान्